अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानाम् उपकाराय तस्मै पाणिनये नमः। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि, अद्य वयं कर्मकारकविषये आलोचयामः। वयं जानीमः एसएसबी पाठ्यक्रमे कारकं निर्दिष्टमस्ति। यद्यपि सिद्धान्तकौमुदी ग्रन्थः निर्दिष्टः, तथापि वाक्यपदीयस्य पुनः महाभाष्यस्य प्रौढग्रन्थानां च आधारेण प्रश्नाः समायान्ति, येषां समाधाने परीक्षार्थिनः कष्टम् अनुभवन्ति। परीक्षार्थिनां कृते मदीयः प्रयासः भवन्तः प्रेरयन्तु, ससावधानं किञ्चित् अवलोकयन्तु। मुख्यांशाः परीक्षायाम् अवश्यम् आगमिष्यन्ति, अतः पुस्तिकायां लिखन्तु। तर्हि तत्र कारकाणि षट् वर्तन्ते। कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। तेषु षट्सु कारकेषु द्वितीयं कारकं भवति कर्मकारकम्। तर्हि किं नाम कर्म? तत्र कर्मणः कति भेदाः सन्ति? तत्र किं किम् उदाहरणं वर्तते इति विषये अद्य वयम् आलोचयामः। आरभामहे। तर्हि प्रथमं तावत् प्रश्नः आगच्छति, किं नाम कर्म? व्याकरणशास्त्रे कर्म किं वर्तते? कर्म अस्ति एका संज्ञा। यथा कर्तृसंज्ञा, कर्मसंज्ञा, करणसंज्ञा, सम्प्रदानम्, अपादानम्, अधिकरणम् इत्यादयः संज्ञाः वर्तन्ते। अतः कर्म अपि एका संज्ञा अस्ति। किं नाम संज्ञा? नामकरणं संज्ञा। परन्तु कर्मसंज्ञाविधायकं सूत्रं किं? केन सूत्रेण कर्मसंज्ञा विहिता? तत्र सूत्रमस्ति कर्तुरीप्सिततमं कर्म। अष्टाध्याय्याः प्रथमाध्याये चतुर्थपादे 49तमं सूत्रमस्ति। कर्तुः इप्सिततमं कर्म भवति। कर्ता क्रियद्वारा यत् इच्छति। कर्तुः यत् इप्सिततमं भवति, क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं भवति। तद्वयं जानीमः, सरलः विषयः सः। तत्र कर्मणि का विभक्तिः भवति? द्वितीया विभक्तिः भवति। कदा? अनुक्ते कर्मणि द्वितीया भवति। यदा कर्म अप्रधानं भवति कर्तृवाच्ये कर्ता प्रधान भवति, कर्म अनुक्तं भवति अप्रधानं, तदानीं कर्मणि द्वितीया भवति। परन्तु कर्मवाच्ये यदा कर्म प्रधानं भवति उक्ते कर्मणि प्रथमा भवति। तदपि जानीमः। परन्तु यदा प्रश्नः आगच्छति कर्म कतिविधं, यदि प्रश्नः आगमिष्यति कर्मणः कति भेदाः सन्ति, तर्हि उत्तरं भवति 7 7 टाइप्स ऑफ कर्म। एवं प्रश्नः आगच्छति, हाउ मेनी टाइप्स ऑफ कर्म? 7 टाइप्स ऑफ कर्म। तर्हि किं किं? तत्रापि भेदत्रयम्। इप्सितकर्म, अनिप्सितकर्म, इतोपि भेदद्वयम् अस्ति, अग्रे पश्यामः। तर्हि आदौ इप्सितकर्मणः कति भेदाः सन्ति? इप्सितकर्म, टाइप्स ऑफ इप्सितकर्म 3 टाइप्स, त्रिविधाः। इप्सितकर्मणः 3 भेदाः सन्ति। यथा निर्वर्त्यकर्म, विकार्यकर्म, प्राप्यकर्म। तर्हि इप्सितकर्मणः कति भेदाः? 3 भेदाः सन्ति। इमे भेदाः अग्रे पुनः सोदाहरणम् आलोच्यन्ते। तदनन्तरं प्रश्नः आगच्छति, अनिप्सितकर्म कतिविधम्? अनिप्सितकर्म अपि द्विविधं भवति। अनिप्सितकर्मणः भेदद्वयं किं किम्? एकं भवति उदासीनकर्म, अपरं भवति द्वेष्यकर्म। एवं क्रमेण अनिप्सितकर्म 2 प्रकारकम्, इप्सितकर्म 3 प्रकारकम्। स्पष्टम्? तदनन्तरं पूर्वोक्तान् भेदान् विहाय, यथा इप्सितकर्मणः भेदत्रयं प्लस अनिप्सितकर्मणः भेदद्वयम् आहत्य कति? 5। एतान् 5 भेदान् विहाय त्यक्त्वा इतोपि भेदद्वयम् अस्ति कर्मणः। तर्हि किं किं वदति? अविवक्षितकर्म, पुनः अन्यपूर्वककर्म। अत्र द्वयं। तर्हि आहत्य 7 भेदाः अभूवन्। पुनः लिखन्तु। प्रथमे भवति निर्वर्त्य, द्वितीय भवति विकार्य, तृतीय भवति प्राप्य,
प्राप्यकर्म, चतुर्थे भवति उदासीनकर्म, पंचम भवति द्वेष्यकर्म, षड् भवति अविवक्षितकर्म, सप्तमे भवति अन्यपूर्वककर्म। एवं क्रमेण कर्मणः कति भेदाः अभूवन्? सप्तभेदाः अभूवन्, सप्तप्रकाराः सन्ति। तदनन्तरम् एकैकं भेदमादाय केन सूत्रेण कर्मसंज्ञा भवति, तत्र किम् उदाहरणं वर्तते तद्विषये आलोचयामः। तर्हि आदौ ईप्सितकर्मणः भेदाः। तत्र ईप्सितकर्मणः कृते सूत्रमस्ति कर्तुरीप्सिततमं कर्म। अनेन सूत्रेण या कर्मसंज्ञां प्राप्नोति, यस्याः कर्मसंज्ञा विधीयते, तत्कर्म ईप्सितकर्म इति उच्यते। यत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा विहिता तत्र ईप्सितकर्म भवति। तत्र ईप्सितकर्मणः भेदत्रयम् एवं निर्मितं। निर्वर्त्यकर्म, निर्वर्त्यकर्म इत्यत्र उदाहरणमस्ति घटं करोति, भस्मं करोति, कुण्डलं करोति, एवमपि उदाहरणम् आगच्छति। तत् लिखन्तु भवन्तः। केवलम् अहम् एकम् उदाहरणं लिखितवान्, इतोपि उदाहरणं भवितुमर्हति। अत्र किं भवति? निर्वर्त्यकर्मणि केवलं विकृतिः उच्यते, न तु प्रकृतिः। परन्तु यदा वयं विकार्यकर्म पश्यामः, तत्र उदाहरणं भवति मृदं घटं करोति। पश्यतु अभिन्नरूपेण अत्र मृदं घटं करोति। मृदमपि उक्तं, मृत् भवति प्रकृति, घटः भवति विकृति, उभयोः ग्रहणं। यदि प्रकृतेः विवक्षा भवति तत्र विकार्यकर्म। यथा काष्ठं भस्मं करोति, तर्हि काष्ठं भवति प्रकृति, भस्म भवति विकृति। परन्तु प्रकृति यदि विवक्षिता तर्हि तत्र विकार्यकर्म भवति। विकार्यकर्म कथं ज्ञातुं शक्यते? प्रकृति पुनः विकृति उभयोः ग्रहणं कृतम्। उभयोः मध्ये कार्यकारणसम्बन्धः अपि भवति। परन्तु निर्वर्त्यकर्मणि केवलं विकृतिः उक्ता। घटं करोति, यदि उदाहरणं ददाति सुवर्णं कुण्डलं करोति, तर्हि तत्र किं भविष्यति? विकार्यकर्म। परन्तु केवलं कुण्डलं करोति यदि उच्यते तर्हि तत्र भवति निर्वर्त्यकर्म। स्पष्टं? तदनन्तरम् अस्ति प्राप्यकर्म। सामान्यरूपेण कर्ता यदा कर्म प्राप्नोति, क्रियया यदा कर्म प्राप्तिः भवति, तत्र प्राप्यकर्म उच्यते। सामान्यतया उदाहरणमस्ति ग्रामं गच्छति। देवदत्तः ग्रामं गच्छति, रामः वेदं पठति इत्यादिषु यत् कर्मपदं दृश्यते तत्र भवति प्राप्यकर्म इति। सः विद्यालयं गच्छति, तर्हि विद्यालयस्य कर्मत्वं वर्तते। परन्तु यदा कर्ता विद्यालयं प्राप्नोति तर्हि विद्यालयः इत्यत्र यत् कर्मपदमस्ति तत्र प्राप्यकर्म वर्तते। तदनन्तरम् अनीप्सितकर्मणः भेदद्वयम्। अनीप्सितकर्मसंज्ञा कथं भवति? तथा युक्तं चानीप्सितम् इति सूत्रेण अनीप्सितकर्मसंज्ञा भवति। ईप्सिततमवत् क्रियया आप्तुम्, ईप्सिततमवत् क्रियया अनीप्सितमपि कारकं कर्मसंज्ञं भवति। ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकम्। यथा ग्रामं गच्छन् तृणं स्पृशति। अत्र उदाहरणं ग्रामं गच्छन् तृणं स्पृशति यद् दत्तमस्ति, एतत् उदासीनकर्मणः उदाहरणम् अस्ति। अत्र उदासीन नाम उपेक्षकर्म अपि वक्तुं शक्यते। उपेक्षकर्म किमर्थम् इत्युक्ते अत्र तृणं यत् अस्ति तत् अनिष्टं नाम अनीप्सितं वर्तते, न इष्टम् आसीत्। तथापि ग्रामगमनवेलायां कर्ता अनिच्छन् स्पृशति, अतः अत्र उदासीनता अस्ति, तदर्थम् उदासीनकर्म। पुनः ओदनं भुञ्जानः विषं भुङ्क्ते इति अत्र द्वेष्यकर्म अस्ति। यतोहि विषं यत् अस्ति तद् द्वेष्यकर्म। कश्चित् पुरुषः अन्यं पुरुषं हन्तुमिच्छति, सः किं करोति? तस्य भोजने विषं स्थापयति। अतः मारयितुं हन्तुं तस्य द्वेष्यं वर्तते। तत्र विषे एव द्वेष्यम् अस्ति, अतः द्वेष्यकर्मत्वेन एतत् उक्तमस्ति। तर्हि अनीप्सितकर्मणः भेदद्वयम् उदासीनं द्वेष्यकर्म। उदासीनकर्मणः उदाहरणमस्ति ग्रामं गच्छन् तृणं स्पृशति, द्वेष्यकर्मणः उदाहरणमस्ति ओदनं भुञ्जानः विषं भुङ्क्ते। एवं क्रमेण अनीप्सितकर्मणः भेदद्वयम् अस्ति। तदनन्तरम् अविवक्षितकर्म यदस्ति,
अविवक्षितकर्मणः अपरं नाम अकथितकर्म अपि वक्तुं शक्यते। यदा अन्यस्य कारकस्य अविवक्षा भवति तत्र यदि कर्मसंज्ञा विधीयते तत्र अविवक्षितकर्म भवति। तदर्थं सूत्रमस्ति अकथितं च इति सूत्रेण अविवक्षितकर्मणः विधानं भवति। यथा उदाहरणमस्ति गां दुग्धी पयः। देवदत्तः दुग्धी, देवदत्तः किं दुग्धी? पयः दुग्धी। पयः भवति इप्सितकर्म, यत् प्राप्यकर्म अपि वक्तुं शक्यते। परन्तु अत्र कस्मात् न गोः, अत्र अपादानत्वम् आसीत्, परन्तु अकथितं च सूत्रेण अपादानस्य अविवक्षा भवति। तत्र कर्मसंज्ञा विधीयते, तदनन्तरं कर्मणि द्वितीया इति सूत्रेण द्वितीया भवति। गोः इति पदे गाम् इति भवति। तर्हि उदाहरणं भवति देवदत्तः गां पयः दुग्धी। अत्र गाम् इति पदे अकथितं कर्म अस्ति, अविवक्षितकर्म वर्तते। तथैव बलिं, तण्डुलान् इत्यादिषु गर्गान्, गर्गेभ्यः 100 दण्डयति, तत्र गर्गान् इति भवति। अतः यस्य अपरस्य नाम अन्यकारकस्य अविवक्षा भवति, अकथितं च सूत्रेण यदि तत्र कर्मसंज्ञा विहिता, तत्र यत् कर्मपदमस्ति गौणकर्म इति वक्तुं वयं शक्नुमः। गौणकर्म, अविवक्षितकर्मणः अपरं नाम भवति गौणकर्म। अतः तस्य अविवक्षितकर्मत्वेन परिगणनं कृतम्। अकथितं च सूत्रे प्रदत्तमानानि उदाहरणानि अपि अत्र समावेष्टुं शक्यते। तदनन्तरम् अन्यपूर्वककर्म, कुत्रचित् सूत्रान्तरलक्षितकर्मत्वेन अपि अविवक्षितकर्म पुनः अन्यपूर्वककर्म उभयोः ग्रहणं क्रियते। अन्यपूर्वककर्म इत्यत्र बहूनि उदाहरणानि भवितुम् अर्हन्ति। कथं? यथा अधिसिंस्थासां कर्म, अत्र आधारस्य कर्मसंज्ञा भवति। कथं? तत्र नियमः अस्ति, अविवक्षा न। तत्र यदि सिंह, स्था, आस् इति एतेषां धातूनां पूर्वं यदि अधि उपसर्गः भवति तदानीं तत्र कर्मसंज्ञा भवति। हरिः वैकुण्ठम् अधिशेते। पुनः दिवः कर्म च इति सूत्रेण अक्षान् दिव्यति, अत्रापि कर्मसंज्ञा भवति। साधकतमकारकं यद् भवति तत्र कर्मसंज्ञा भवति। तर्हि करणकारकम् आसीत्, विकल्पेन अत्र कर्म विहितम्, अतः अत्रापि अन्यपूर्वकं कर्म भवति। पुनः क्रुधद्रुहोरुपसृष्टयोः कर्म, अत्र उपसृष्टयोः भविष्यति, सृष्ट इति अस्ति, उपसृष्ट टकार भवति। तर्हि क्रुधद्रुहोरुपसृष्टयोः कर्म इत्यत्र किं भवति? क्रुध्यति केवलं भवति चेत् यं प्रति कोपः भवति तत्र भवति चतुर्थी सम्प्रदानसंज्ञा। परन्तु यदि उपसर्गः भवति, अभिक्रुध्यति वदामः, तर्हि हरिम् अभिक्रुध्यति भवति, न तु हरये। तर्हि हरिम् इत्यत्र कर्मसंज्ञा केन विहिता? अत्र क्रुधद्रुहोरुपसृष्टयोः कर्म इति सूत्रेण। तर्हि अत्र यत् कर्मपदमस्ति अत्र अन्यपूर्वकं कर्म वर्तते। एवं अन्यानि अपि उदाहरणानि भवितुमर्हन्ति। यथा अभिनिविशस्ते सन्मार्गम्, अत्रापि अभिनिविशश्च, अधिसिंस्थासां कर्म, उपान्वध्याङ्वशः इत्यादिषु अपि वयम् अन्यपूर्वककर्मत्वेन ग्रहणं कर्तुं शक्नुमः। एवं प्रकारेण अत्र कर्मणः भेदाः आलोचिताः, सोदाहरणम् आलोचितं। मम यथाशक्ति अहं प्रतिपादितवान्। चिन्तयामि भवतां कृते अवश्यं लाभदायकः भविष्यति। परीक्षायाः कृते भवतां सर्वेषां कृते मदीया शुभकामना वर्तते। सर्वेभ्यः पुनः पुनः शुभकामनाः वितन्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। पुनर्मिलामः।